शीतलीकरणम् देववन्दनम् आत्मवन्दनम् करोत् प्रक्षाल्य स्तुतिपाठम् पठेत् महिमानस चन्द्रेत्र पूर्वे साध्या सन्ति देवाः ओम् राजाधिराजाय प्रसय्य साहिने नमो वयम् वै श्रवणाय कुरुमहे समे कामान् काम काम मङ्गलमूर्ति तमेव माता च पिता तमेव तमेव बन्धो च सखा तमेव तमेव विद्या द्रविणम् तमेव तमेव सर्वम् मम देव देव कृष्ण पिंगाक्षं गजोक्रं चतुर्थकं लंबोदरं पंचमं षष्ठं चिकटं सप्तमं विघ्न राजेन्द्र धुरन्नत साष्टकं गणपति बाप्पा गणेश गणेश गणपति बाप्पा